अथ श्री अद्भुतरामायणे पञ्चदशः सर्गः हनुमत्कृतः श्रीरामचन्द्रस्तवराजः ध्यात्वा हृदिस्थं प्रणिपत्य मूर्ध्ना बद्धाञ्जलिर्वायुसुतो महात्मा ओङ्कारमुच्चार्य विलोक्य देव मन्तः शरीरे निहितं गुहायाम् रामं महात्मानमकुण्ठशक्तिं सनन्दमुख्यैः स्तुतमप्रमेयम् तुष्टाव च ब्रह्ममयैर्वचोभि रानन्दपूर्णायतमानसः सन् त्वामेकमीशम् परमं पुराणं प्राणेश्वरं राममनन्तयोगं नमामि सर्वान्तरसन्निविष्टं प्रचेतसं ब्रह्ममयं पवित्रम् पश्यन्ति त्वां मुनयो ब्रह्मयोनिं दान्ताः शान्ता विमलं रुक्मवर्णम् ध्यात्वात्मस्थमचलं स्वे शरीरे कविं परेभ्यः परमं परञ्च त्वत्तः प्रसूता जगतः प्रसूतिः सर्वात्मसृष्टेः परमाणुभूतः अणोरणीयान्महतो महीयां स्त्वामेव सर्वे प्रवदन्ति सन्तः हिरण्यगर्भो जगदन्तरात्मा त्वत्तोऽधिजातः पुरुषः पुराणः स जायमानो भवता विसृष्टो यथा विधानं सकलं ससर्ज त्वत्तो वेदाः सकलाः संप्रवृत्तास्त्वय्येवान्ते संस्थितिं ते लभन्ते पश्यामि त्वां जगतो हेतुभूतं नृत्यन्तं स्वे हृदये सन्निविष्टम् त्वयैवेदं भ्राम्यते ब्रह्मचक्रं मायावीत्वं जगतामेकनाथः नमामि त्वां शरणं सम्प्रपद्ये योगात्मानं चित्पतिं दिव्यनृत्यम् पश्यामि त्वां परमाकाशमध्ये नृत्यन्तं ते महिमानं स्मरामि सर्वात्मानं बहुधा सन्निविष्टं ब्रह्मानन्द मनुभूयानुभूय ओंकारस्ते वाचको मुक्तिबीजं त्वमक्षरं प्रकृतौ गूढरूपम् त्वं त्वां सत्यं प्रवदन्तीह सन्तः स्वयं प्रभं भवतो यत्प्रकाशम् स्तुवन्ति त्वां सततं सर्वदेवा नमन्ति त्वामृषयः क्षीणदोषाः शान्तात्मानः सत्यसन्धं वरिष्ठम् विशन्ति त्वां यतयो ब्रह्मनिष्ठाः एको वेदो बहुशाखोह्यनन्त स्त्वामेवैकं बोधयत्येकरूपम् संवेद्यं त्वां शरणं ये प्रसन्ना स्तेषां शान्तिः शाश्वती नेतरेषाम् भवानीशो अणिमादिमांस्तेजो राशिर्ब्रह्मविश्वं वरिष्ठः आत्मानन्दं चानुभूयानुशेते स्वयं ज्योतिर्वचनो नित्यमुक्तः एको देव
स्त्वं करोषीह विश्वं त्वं पालयस्यखिलं विश्वरूपः त्वय्येवान्ते विलयं विन्दतेदं नमामि त्वां शरणं त्वां प्रपन्नः त्वामेकमाहुः परमं चरामं प्राणं वहन्तं हरिमित्रमीशम् इन्दुं मृत्युमनलं चेकितानं धातारमादित्यमनेकरूपम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययः शाश्वत धर्मगोप्ता सनातनस्त्वं पुरुषोत्तमोऽसि त्वमेव विष्णुश्चतुराननस्त्वं त्वमेव रुद्रो भगवानपीशः त्वं विश्वनाभिः प्रकृतिः प्रतिष्ठा सर्वेश्वरस्त्वं परमेश्वरोऽसि त्वामेकमाहुः पुरुषं पुराण मादित्यवर्णं तमसः परस्तात् चिन्मात्रमव्यक्तमचिन्त्यरूपं खं ब्रह्मशून्यं प्रकृतिं निर्गुणं च यदन्तरा सर्वमिदं विभाति यदव्ययं निर्मलमेकरूपम् किमप्यचिन्त्यं तव रूपमेकं यदन्तरायत् प्रतिभाति तत्त्वम् योगेश्वरं रूपमनन्तशक्तिं परायणं ब्रह्मतनुं पवित्रं नमाम सर्वे शरणार्थिनस्त्वां प्रसीदभूताधिपते प्रसीद त्वत्पादपद्मस्मरणादशेषं संसारबीजं विलयं प्रयाति मनो नियम्य प्रणिधाय कायं प्रसादयाम्येकरसं भवन्तम् नमोऽस्तु रामाय भवोद्भवाय कालाय सर्वैकहराय तुभ्यं नमोऽस्तु रामाय कपर्दिने ते नमोऽग्नये दर्शय रूपमग्र्यं ततः स भगवान् रामो लक्ष्मणेन सह प्रभुः संहृत्य परमं रूपं प्रकृतिस्थोऽभवत् स्वयम् स तस्य स्तवमाकर्ण्य वायुपुत्रस्य धीमतः प्राहगम्भीरया वाचा हनूमन्तं रघूत्तमः स्तोष्यन्ति येन या स्तुत्या ते यास्यन्ति परां गतिम् स्थिरो भव हनूमंस्त्वं कार्यमौपैकं कुरु इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अद्भुतोत्तरकाण्डे हनूमत्कृत स्तवराजे पञ्चदशः सर्गः